पंक्ति सोल्लु सूर्यनारायणं वन्दे देवीं त्रिपुरसुन्दरी निरन्तरं कुत्र आरम्भणीयम् एवं येषां त्रयाणां ये एवं विद्वानाम् अमावास्यां विजेते इति येषां त्रयाणां ये एवं समाप्तं वा तत् तत् समाप्तं। कुत्र आरम्भणीयम् पृथस्य पृथस्याम् अमावास्याम् अभिमुच्यते 16 तथा एवं स्थिते दर्शपूर्णमासाभ्यां तज्जातं वा समुदायाभ्यां परस्परसहिताभ्यां स्वर्ग अपूर्वं कुर्यादित्यर्थः तावद्दूरम् अस्माभिः दृष्टम् दर्शपूर्णमासाभ्यां समुदायाभ्यां परस्परसहिताभ्यां स्वर्गापूर्वं कुर्यात् इत्यर्थः इति पर्यन्तम् अस्माभिः पठितम् तत्र कालद्वयवर्तिनोः समुदाययोः इदानीं तत्र यूट्यूब् लैव् गत्वा पश्यन्तु मम स्क्रीन् दृश्यते वा इति स्क्रीन् दृश्यते वा तत्र न स्क्रीन् दृश्यते वा चार्ट् मम यत् चार्ट् अहं प्रदर्शयन् अस्मि तद् दृश्यते वा स्लैड् दृश्यते किल सम्यक् एतदेव अपेक्षितं पश्यतु इदानीं दर्शपूर्णमासाभ्यां समुदायाभ्यां परस्परसहिताभ्यां स्वर्गापूर्वं कुर्यात् इत्यर्थः पर्यवसन्नः अवगतं वा दृश्यते वा न वा दीयतां तदेव अपेक्षितं पर्याप्तं तदेव पश्यतु दर्शे त्रयः प्रधानयागाः इदानीं मम मौस् तत्र चलत् दृश्यते वा दर्शे त्रयः तद् म्यूट् कुर्वन्तु दर्शे त्रयः प्रधानयागाः आग्नेययागः ऐन्द्रदधियागः ऐन्द्रपयोयागः पौर्णमास्यां त्रयः प्रधानयागाः आग्नेययागः अग्निशोमीयागः उपांशयाजम् अन्तरायजति इति मध्ये विहितः उपांशयाजः तथा च पौर्णमास्याम् एकः प्रयोगः अमावास्यायाम् अन्य एव प्रयोगः 15 दिनानन्तरमेव अग्रिमप्रयोगः आरभ्यते क्लेशो नास्ति तत्र पौर्णमास्याम् अमावास्यां च किमस्ति प्रयाज अनुयाज आज्यभागादि अङ्गयागाः अपि सन्ति अङ्गयागाः प्रयोगभेदेन पुनः पुनः आवर्तनीयाः भवन्ति षड् प्रधानयागाः त्रयः प्रधानयागाः पौर्णमास्यां त्रयः प्रधानयागाः अमावास्यायाम् इति वर्तते किल तत्र षण्णां प्रधानयागानामपि अङ्गभूताः एते प्रयाजादयः किन्तु प्रयोगभेदः वर्तते पौर्णमास्याम् एकः प्रयोगः अमावास्यायाम् एकः प्रयोगः इति कारणतः एते सन्ति किल प्रयाज अनुयाज आद्यभागाः एते पौर्णमास्याम् एकवारं पुनः अमावास्यायामपि एकवारं एते अङ्गयागाः पुनः पुनः अनुष्ठातव्याः भवन्ति कुतः एते त्रयः प्रधानयागाः अन्ये अनन्तरं प्रयोगः समापितः पुनः अन्ये त्रयः प्रधानयागाः क्रियन्ते इति कृत्वा एते अङ्गयागाः पुनः तत्रापि आवर्त्यन्ते तथा च इदानीम् एवं स्थितिरस्ति प्रधानयागत्रयं प्रधानयागस्य एकैकस्यापि अनुष्ठानेन एकैकम् अपूर्वम् उत्पत्त्यपूर्वम् उत्पद्यते इति उत्पत्त्यपूर्वस्थानापन्नं तद् हार्टिन् इति चिन्तयामः प्रधानयागजन्यम् उत्पत्त्यपूर्वम् एवम् अङ्गानामपि मिलित्वा खलु प्रधान उपकारः मिलित्वा प्रधान उपकारः अङ्गानां कर्तव्यः इति कृत्वा एकैकस्यापि अङ्गस्य अनुष्ठानेन पुनः एकम् उत्पत्त्यपूर्वं जायते अङ्गस्य अनुष्ठानेनापि उत्पत्त्यपूर्वं जायते
इदानीम् इमानि उत्पत्त्यपूर्वाणि किं कुर्वन्ति? प्रधानयागानाम् एकैकस्यापि प्रधानयागस्य एकम् उत्पत्त्यपूर्वम् उत्पद्यते इति उक्तं किल? तर्हि प्रधानानाम् उपकारं कुर्वन्ति इत्युक्तौ प्रधानजन्य उत्पत्त्यपूर्वाणां परमापूर्वजनने उपकारं कुर्वन्ति इति पूर्वं दृष्टं, यत्र एकं प्रधानं वर्तते। अत्र त्रयः प्रधानयागाः सन्ति इति कृत्वा समुदायापूर्वजनने उपकारं कुर्वन्ति। अतएव अत्र पिङ्क् वर्णे समुदायापूर्वः इति मया अत्र कीवर्ड् अपि योजितमस्ति। समुदायापूर्वजनने उपकारं कुर्वन्ति। एवं पुनः दर्शप्रयोगे किं क्रियते? अंगयागजन्य उत्पत्त्यपूर्वाणि प्रधानयागजन्य उत्पत्त्यपूर्वाणां कृते उपकारं कुर्वन्ति। कुत्र? समुदायापूर्वजनने। तर्हि ये समुदायापूर्वद्वयं सम्पद्यते दर्शपूर्णमासयागाभ्यां प्रयोगाभ्याम् इत्यर्थः। समुदायापूर्वद्वयेन एकं परमापूर्वम् अनन्तरम् उत्पद्यते। तदेव पर्पल् कलर् मध्ये मया परमापूर्वं योजितमस्ति। एतच्च परमापूर्वम् आजन्म तिष्ठति, अनन्तरं यदा तत् फलं स्वर्गादिरूपम् उत्पादनीयं तदानीं फलम् उत्पादयति। किं परमापूर्वं फलम् उत्पादयति? तर्हि दर्शपूर्णमासप्रकरणे अयं विशेषः वर्तते। इदानीं क्लेशो न भविष्यति। इदानीं पङ्क्तिं पठामः। एवं स्थिते दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इत्यस्य अयमर्थः। दर्शपूर्णमासाभ्यां परस्परसहिताभ्यां, पश्यतु परस्परसाहित्यं कथं। पौर्णमासप्रयोगः समाप्तः, पक्षात् 15 दिनेभ्यः प्राक् सः प्रयोगः समाप्तः। दर्शप्रयोगः इदानीम् आरभ्यते। दर्शपूर्णमासाभ्यां मिलित्वा स्वर्गः फलम् इति वेदः वदति। दर्शपूर्णमासाभ्यां स्वर्ग कथम् साहित्यम् इति शङ्का भवति किल? अपूर्वद्वारा साहित्यं। तच्च अपूर्वं समुदायापूर्वम् तच्च अपूर्वम् अत्र समुदायापूर्वरूपं वर्तते। तच्च अपूर्वं समुदायापूर्वं। तर्हि समुदायापूर्वद्वारा, तर्हि इदम् अपूर्वं तावत् यदा समुदायापूर्वं वर्तते, अत्र मया पिङ्क् वर्णे योजितमस्ति, इदं च आत्मनि तिष्ठति। दर्शप्रयोग अनुष्ठानपर्यन्तं, पौर्णमासप्रयोगे एव आरम्भः, दर्शप्रयोगानुष्ठानपर्यन्तम् इदं समुदायापूर्वं तिष्ठति। अत्र च अंगयागाः प्रधानस्य समुदाय अन्यसमुदायापूर्वजनने उपकारं कुर्वन्ति। तर्हि समुदायापूर्वद्वयं सम्भवति। एताभ्यां समुदायापूर्वद्वयाभ्याम् एकं परमापूर्वम् उत्पद्यते इति रीतिः। तत्र कथं कालद्वयवर्तिनोः, पश्यतु अयमेव प्रश्नः, कालद्वयवर्तिनोः समुदाययोः दर्शे एकः समुदायः, पौर्णमास्याम् एकः समुदायः इति समुदाययोः परस्परसाहित्यम् इति आकाङ्क्षायाम् इति प्रश्ने शङ्कायां सत्यां स्वरूपेण साहित्याभावेपि त्रिकात् त्रिकात् प्रधानत्रयं प्रधानत्रयम् इति प्रधानत्रयद्वयेन त्रिकात् त्रिकात् एकैकम् अपूर्वं जायते। तद्वारा द्वयोः समुदाययोः साहित्यम् इत्युच्यते। तदानीं प्रश्नः, एकैकस्य त्रिकस्य त्रिकापूर्वजनकत्वं कथम् इत्याकाङ्क्षायां प्रयाज अनुयाजादि पूर्वोत्तर अंगकलाप विशिष्टस्य एकैकस्य त्रिकस्य समुदायापूर्वजनकत्वम्। अतएव अंगापूर्वाण्यपि अत्र अपेक्षितानि। अंगापूर्वजनित उपकार सहितेन प्रधानत्रयजन्य उत्पत्त्यपूर्वेण त्रिकापूर्वोत्पत्तिः जायते इति रीतिः। तत्र इदं वीडियो सम्यक् स्लो कृत्वा पास् कृत्वा अपि भवन्तः श्रोतुं शक्नुवन्ति। अवगमः नास्ति चेत् एवं कर्तुं शक्यते। अत एव मया एवं कृतमस्ति। एकैकस्य त्रिकस्य सर्वाङ्गसाहित्यं स्वरूपेण न सम्भवति इति त्रिभिर्यागैः। तदेव एकैकस्य त्रिकस्य नाम आग्नेय अग्निशोमीय उपांशयाज इति त्रिकं स्वीकुर्मः। प्रयाज अनुयाज आज्य भागादिभिः साहित्यं नास्ति किल, स्वरूपेण साहित्यं नास्ति। अतः एव उत्पत्ति अपूर्वद्वारा नाम मिलित्वा एकस्मिन् काले तो अनुष्ठानं न सम्भवति। अतः इमानि उत्पत्त्यपूर्वाणि तत्र साहित्यसम्पत्त्यर्थं स्वीक्रियन्ते। उत्पत्त्यपूर्वद्वारा त्रिभिर्यागैः त्रीणि उत्पत्त्यपूर्वाणि जायन्ते, तद्वारा सर्वाङ्गसाहित्यम्
अंगानामपि प्रयाजादीनां स्वरूपेण प्रधानसाहित्याभावात् तत्तदुत्पत्त्यपूर्वद्वारा साहित्यं वाच्यम् एवं वक्तुं तथा च इति निगमनं क्रियते कथं प्रधानजन्य उत्पत्त्यपूर्वाणाम् अत्र भवन्तः स्क्रीन् पश्यन्ति चेत् अवगम्यते प्रधानजन्य उत्पत्त्यपूर्वाणां प्रयाजादि जन्यैः उत्पत्त्यपूर्वैः अत्र अत्र च सन्ति प्रयाजादिजन्यैः उत्पत्त्यपूर्वैः साहित्यं यदस्ति तदेव प्रधानानाम् अङ्गविशिष्टत्वरूपं साङ्गत्वं साङ्गत्वं नाम अङ्गसाहित्यं कथम् एवमेव उत्पत्त्यपूर्वद्वारा एवञ्च पौर्णमास्याम् आग्नेयादिजन्यैः त्रिभिरपूर्वैः आग्नेयादिजन्यैः त्रिभिरपूर्वैः अनन्तरं प्रयाजादिजन् आग्नेयादिजन्यैः अर्थात् आग्नेययागः अग्निशोमीय उपांशयाज च इति जन्यैः त्रिभिरपूर्वैः प्रयाजादिजन्य उत्पत्त्यपूर्व सचिवैः एते प्रयाजादिजन्य उत्पत्त्यपूर्वाणि एतानि सहकारं कुर्वन्ति आग्नेयादिजन्य उत्पत्त्यपूर्वाणां सचिवैः समुदायापूर्वम् एकं जन्यते इदानीं मया प्रदर्श्यमानमस्ति स्क्रीन् मध्ये समुदायापूर्वम् एकम् इदमेव जन्यते समुदाय अपूर्वमेकं समुदायापूर्वम् इति एकं जन्यते तथा दर्शेऽपि एवमेव दर्शेऽपि आग्नेयादिजन्य उत्पत्त्यपूर्वैः आग्नेय ऐन्द्रद्वयजन्य पश्यतु आग्नेय ऐन्द्रदधि ऐन्द्रपयोयागः इति ऐन्द्रद्वयजन्य जन्यैः त्रिभिरपूर्व अत्र दोषः अस्ति शोधनीयं जन्यैः त्रिभिरपूर्वैः अंगोत्पत्त्यपूर्व सचिवैः एतानि त्रीणि अपूर्वाणि अंगोत्पत्त्या अंगजन्य उत्पत्त्यपूर्वैः उपकृतानि सचिवैः एकं त्रिकापूर्वं पुनः अन्यदेकं त्रिकापूर्वं जन्यते किञ्चित् स्लो भवति अत्र पाठयित्वा किञ्चित् कालानन्तरं नाम एतत् पाठनं जूम् स्वीकरोति जूम् स्वीकृत्य यूट्यूब् कृते ददाति यूट्यूब् अपि भवतः नेट्वर्क् प्रोवैडर् कृते ददाति इति विलम्बः भवति भवतः जियो वा एर्टेल् वा किमपि तदनन्तरं यूट्यूब् ददाति किल अत्र श्रमः विलम्बः भवति अनन्तरं पास् कृत्वा सावधानम् एकवारं पश्यन्तु अवगमो भवति तथा दर्शेऽपि आग्नेय ऐन्द्रद्वयजन्य जन्यैः त्रिभिरपूर्वैः अङ्गं जातं त्रिकापूर्वं जायते ताभ्यां त्रिकापूर्वाभ्यां तर्हि त्रिकापूर्वद्वयं सम्पन्नं ताभ्यां त्रिकापूर्वाभ्याम् आग्नेयाद्युत्पत्त्य त्रिकापूर्वाणि त्रिकापूर्वद्वयं कीदृशम् आग्नेयाद्युत्पत्त्यपूर्वतृतयद्वयजन्यम् इत्युक्तौ आग्नेय उपांशयाज अग्निशोमीय इति एतद् यागत्रयजन्य उत्पत्त्यपूर्वत्रयजन्यम् एकं त्रिकापूर्वं पुनः आग्नेय ऐन्द्रद्वयजन्य उत्पत्त्यपूर्वत्रयजन्यम् एकं समुदायापूर्वम् उत्पत्त्यपूर्वतृतयद्वयजन्याभ्यां फलजनकीभूतं फलोत्पादकं फलापूर्वनामकम् एकं जायते ततश्च फलं जायते तथा च सर्वांग उपकृताभ्यां दर्शपूर्णमासाभ्यां अपूर्वद्वारा स्वर्गं कुर्यात् इति फलापूर्व निष्पत्तये फलापूर्व उत्पादनीयम् इति कृत्वा सांगप्रधान कर्तव्यता बोधको विधिः प्रयोगविधिः तथा च प्रयोगविधिविषये एव अस्माभिः आरब्धम् अंगसहित प्रधान कर्तव्यता बोधको विधिः प्रयोगविधिः इति आरब्धम् तत्र एकमेव प्रधानं यत्र अस्ति तत्र कल्पनं सुलभम् एकमेव प्रधानमस्ति अतः अंगोत्पत्त्यपूर्वं सर्वम् अंगजन्यम् उत्पत्त्यपूर्वं सर्वमपि प्रधानजन्य उत्पत्त्यपूर्वस्य उपकारं कुर्वन्ति कुत्र उपकुर्वन्ति प्रधानजन्य उत्पत्त्यपूर्वं फलापूर्वम् उत्पादयेत् प्रधानजन्य उत्पत्त्यपूर्वेण फलापूर्वम् उत्पादनीयम् इत्येतदर्थम् अंगापूर्वाणि उपकुर्वन्ति इति तत्र क्लेशः नास्ति किन्तु यत्र प्रयोगः अन्यः नाम मिलित्वा एकस्मात् प्रयोगात् अपरस्माच्च प्रयोगात् मिलित्वा एकं फलापूर्वम् उत्पादनीयम् एवं तत्रैव च प्रधानानाम् एकत्वं नास्ति नानात्वमस्ति अनेके प्रधानाः सन्ति तत्र पौर्णमास्यां त्रयः प्रधानयागाः अमावास्या इति तादृशस्थले
एकस्मिन् प्रयोगसमाप्तौ एकस्यां प्रयोगसमाप्तौ एकम् अपूर्वं जायते तत् समुदायापूर्वम् इति उच्यते अन्यस्मात् प्रयोगाच्च एकम् एवं रीत्या नाना प्रयोगाः प्रयोगद्वये अस्माभिः अयं विचारः कृतः दर्शपूर्णमास इति प्रयोगद्वयम् एवम् अन्ये बहवः प्रयोगाः सन्ति चेदपि एवं रीत्यैव अस्माभिः चिन्तयितुं शक्यते अत्र यत् अवगतमस्ति तेनैव क्रमेण समुदायापूर्वम् एकैकस्य प्रयोगस्य कल्पनया एवं महापरमापूर्व उत्पत्तिः कथं भवति इति तत्र स्वयं कल्पयितुं शक्यते एकः प्रयोगश्चेत् एकं समुदायापूर्वं निष्पन्नं तत्र समुदायापूर्वनिष्पत्त्यर्थम् अङ्ग नाम अङ्गानां परमापूर्वजनने उपकारः क्रियते इति कुत्र एकः एव प्रधानयागः यत्र वर्तते तत्र अङ्गजन्य उत्पत्त्यपूर्वाणि समुदायापूर्व उत्पादने उपकारं कुर्वन्ति इति एतादृशस्थले विशेषः तदेव दर्शपूर्णमासयोस्तु विशेषः इति आरब्धं यदाग्नेयः अष्टाकपालः इति आरब्धं किल कः विशेषः अयमेव अङ्गजन्य उत्पत्त्यपूर्वं प्रधानजन्य उत्पत्त्यपूर्वस्य उपकारं करोति कस्मिन् विषये प्रधानजन्य उत्पत्त्यपूर्वेण फलापूर्वं जननीयं चेत् उपकारं करोति कुत्र एकं प्रधानमस्ति चेत् प्रधानकर्म एकमस्ति चेत् प्रधानजन्य उत्पत्त्यपूर्वस्य समुदायापूर्वजनने उपकारं कुर्वन्ति यत्र प्रयोगभेदः अनेके प्रधानयागाश्च सन्ति तादृशस्थले इति दर्शपूर्णमासप्रकरणे विशेषः वर्तते अपूर्वकल्पनायां विशेषः वर्तते तथा च अपूर्वकल्पना किमर्थम् आगता इत्युक्तौ प्रयोगविध्यमगमार्थं प्रयोगविधिः किं बोधयति अङ्गसहितप्रधान अनुष्ठानं बोधयति अङ्गसहितप्रधान अनुष्ठानं कथं बोधयितुं शक्यते अङ्गानि तावत् पूर्वम् अनन्तरं च अनुष्ठीयन्ते कथं सह भवन्ति अङ्गानि इति विचारः आगतः तदानीम् अपूर्वद्वारा साहित्यमेव वक्तुं शक्यते इति आनीतम् अपूर्वकल्पनाप्रकारे अयं विशेषः वर्तते दर्शपूर्णमासप्रकरणे इति सारतया अवगन्तुं शक्यते एतावत् पाठत्रयं वा चतुष्टयं यावद् उक्तं तत् एवं रूपेण सारतया अवगन्तुं शक्यते तथा च इतः परं विधित्रैविध्यम् आरभ्यते अपूर्वनियमपरिसङ्ख्याभेदेन विधित्रैविध्यम् अर्थात् प्रकारान्तरेण भेदः एतावत्पर्यन्तं विधिवाक्यमेव ब्राह्मणवाक्यं कर्मोत्पत्तिवाक्यं गुणवाक्यं फलवाक्यम् इत्यादि भेदाः चिन्तिताः इदानीम् अन्यः प्रकारः अन्येन प्रकारेण विधिः त्रिविधः अपि भवति इति आरभ्यते अपूर्वनियमपरिसङ्ख्याविधयः इति तद्विषये एतावन् क्लेशः न भवति तत् क्रमेण इतः परं वेगेन गच्छति अत्र वयं समापयामः सूर्यनारायणं वन्दे देवीं त्रिपुरसुन्दरी गुरुराधिगतार्थांश्च निरन्तरम्